तत्श्रवणमात्रेण ब्रह्मज्ञानं यथो भवेत्। ब्रह्मज्ञानावलीमाला सर्वेषां मोक्षसिद्धये। असङ्गोऽहम् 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 पुनः पुनः सच्चिदानन्दरूपोऽहम् अहमेवाहमव्ययः। नित्यशुद्धविमुक्तोऽहं निराकारोऽहमव्ययः। पूर्णानन्दस्वरूपोऽहम् अहमेवाहमव्ययः। नित्योऽहं निरवध्योऽहं निराकारोऽहमच्युतः। परमानन्दरूपोऽहम् अहमेवाहमव्ययः। शुद्धचैतन्यरूपोऽहम् आत्मा रामोऽहमेव च। अखण्डानन्दरूपोऽहम् अहमेवाहमव्ययः। प्रत्यक्चैतन्यरूपोऽहम् शान्तोऽहम् प्रकृते पर। शाश्वतानन्दरूपोऽहम् अहमेवाहमव्ययः। तत्त्वातीतपरात्माहम् अध्यातीतपरशिवः। मायातीतः परं ज्योति अहमेवाहमव्ययः। नानारूपव्यतीतोऽहं चिदाकारोऽहमच्युतः। सुखरूपस्वरूपोऽहम् अहमेवाहमव्ययः। माया तत्कार्यदेहादि मम नास्त्येव सर्वदा। स्वप्रकाशैकरूपोऽहम् अहमेवाहमव्ययः। गुणत्रयव्यतीतोऽहं ब्रह्मादीनां च साक्ष्यहम्। अनन्तानन्दरूपोऽहम् अहमेवाहमव्ययः। अन्तर्यामि स्वरूपोऽहं कूटस्थः सर्वगोऽस्म्यहम्। परमात्मस्वरूपोऽहम् अहमेवाहमव्ययः। निष्कलोऽहं निष्क्रियोऽहं सर्वताद्यः सनातनः। अपरोक्षस्वरूपोऽहम् अहमेवाहमव्ययः। द्वन्द्वादिसाक्षिरूपोऽहम् अचलोऽहं सनातन। सर्वसाक्षिस्वरूपोऽहम् अहमेवाहमव्ययः। प्रज्ञानघन एव विज्ञानघन एव च। अकर्ताहम् अभोक्ताहम् अहमेवाहमव्ययः। निराधारस्वरूपोऽहम् सर्वाधारोऽहमेव च। आप्तकामस्वरूपोऽहम् अहमेवाहमव्ययः। तापत्रय विनिर्मुक्तो देहत्रय विलक्षणः। अवस्थात्रय साक्षस्मि चाहमेवाहमव्ययः। दृग्दृश्य द्वौ पदार्थौ स्तः परस्परा विलक्षणौ। दृग्ब्रह्म दृश्यमायेति सर्ववेदान्तडिण्डिमः। अहं साक्षीति यो विद्या विविच्छैवं पुनः पुनः स एव मुक्तसः विद्वान् इति वेदान्तडिण्डिमः। घटकुटियादिकं सर्वं मृत्तिकामात्रमेव च। तत्सद्ब्रह्म जगत् सर्वम् इति वेदान्तडिण्डिमः। ब्रह्म सत्य जगत् मिथ्या जीवो ब्रह्मैव न पर। अनेन वेद्यं सच्छास्त्रम् इति वेदान्तडिण्डिमः। अन्तर्ज्योतिः बहिर्ज्योतिः प्रत्यग्ज्योतिः परात्परः। ज्योतिर्ज्योतिः स्वयं ज्योतिः आत्मज्योतिः शिवो अस्म्यहम्। This used to come in the earlier days, Gurudev's meditation life as appendix. So this tune has to be different. Okay. What you sang is very good, but they are meditative verses. They have to be in the mantra style. They have to be and choose only 4 or 5. Slowly, effectively, mantra style. Because they are meditative verses. Don't have to chant all the 20, 24. Okay.